श्री गणपति अथर्वशीर्षम् हरि ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सैषा गणेशविद्या गणगऋषिः निसृगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम्
यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विसिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभीति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपते त्रैलोक्यमोहन कवचम्। ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षणे पातु सर्वसिद्धिसमर्पकं। हृल्लेखासोत्रयो पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणं। ग्लौं गौं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वंशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानाय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयो स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वमग्रतः पातु गणेशः पृष्ठतस्तथा। दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः। दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपस्तथा। दक्षिणस्यां गिरिजजो
नैऋत्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः कौवेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहाम्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्युर्भवेत् स्वयं इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिता प्रिये महागणपतेर्ये दिव्यं कवचन्मन्मुखोदितं गुरुर्भ्यस्य विधिर्वत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु याधिकारी जपादिषु देवमभ्यर्च्य विधिर्वत्ता पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जपत्वा दशांशं हवनादिकं ततस्तु सिद्धिकवचः पूर्णतामदनुपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूले नैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजाया फलमवाप्नुयात् विलिख्य भोजपत्रे तु स्वर्णस्थधारयेद्यदि कंठे वा दक्षिणे बाहु सकुर्यादासवज्जगत् त्रैलोक्यं सुभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति स्पर्धन् निर्धूर्य भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयंकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकम् श्रीगणपति अथर्वशीर्षं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः
त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सहसा गणेशविद्या गणगर्षिः निसृगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्।
नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपते त्रैलोक्यमोहन कवचम् ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षणे पातु सर्वसिद्धिसमर्पकं हृल्लेखासूत्रयो पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गौं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वंशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानाय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयो स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वमग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपस्तथा दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः कौवेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहाम्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्युर्भवेत् स्वयं इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिता प्रिये महागणपतेर्ये दिव्यं कवचन्मन्मुखोदितं गुरुर्भ्यस्य विधिर्वत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्याधिकारी जपादिषु देवमभ्यर्च्य विधिर्वत्ता पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जपत्वा दशांशं हवनादिकं ततस्तु सिद्धिकवचः पूर्णतामदनुपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे
पुष्पाञ्जल्यष्टकं दत्त्वा मूले नैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजाया फलमवाप्नुयात्। विलिख्य भोजपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहु सकुर्यादासवज्जगत्। त्रैलोक्यां सुभवत्येव त्रैलोक्यविजयी भवेत्। तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च। मान्यानि कुसुमानीव सुखदानि भवन्ति हि। स्पर्धन् निर्धूर्य भवने लक्ष्मीर्वाणी मुखे वसेत्। इदं कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि। सर्वशत्रुक्षयंकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकम्। श्रीगणपति अथर्वशीर्षं हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वां साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं वस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम्। एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सैषा गणेशविद्या गणगर्षिः निसृगायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परं
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात न बिभीति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपते त्रैलोक्यमोहन कवचम्। ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षणे पातु सर्वसिद्धिसमर्पकं। हृल्लेखासोत्रयो पातु
सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गौं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वंशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानाय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयो स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वमग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपस्तथा दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः कौवेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहाम्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्युर्भवेत् स्वयं इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिता प्रिये महागणपतेर्ये दिव्यं कवचन्मन्मुखोदितं गुरुर्भ्यस्य विधिर्वत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्याधिकारी जपादिषु देवमभ्यर्च्य विधिर्वत्ता पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जपत्वा दशांशं हवनादिकं ततस्तु सिद्धिकवचः पूर्णतामदनुपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूले नैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजाया फलमवाप्नुयात् विलिख्य भोर्जपत्रे तु स्वर्णस्तधारयेद्यदि कंठे वा दक्षिणे बाहु सकुर्यादासवज्जगत् त्रैलोक्यं सुभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति स्पर्धन् निर्धूर्य भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयंकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकम् श्रीगणपति अथर्वशीर्षं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्याम्
औ पश्चात्तात् औ पुरस्तात् औ उत्तरात्तात् औ दक्षिणात्तात् औ चोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सैषा गणेशविद्या गणगर्षिः निसृगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थो शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभीति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति
यः साज्य समिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपते त्रैलोक्यमोहन कवचम्। ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षणे पातु सर्वसिद्धिसमर्पकं। हृल्लेखासोत्रयो पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणं। ग्लौं गौं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वंशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानाय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयो स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वमग्रतः पातु गणेशः पृष्ठतस्तथा। दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः। दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपस्तथा। दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः। प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः। कौवेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः। अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः। एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः। इदं कवचमाहाम्यं न देयं यस्य कस्यचित्। यस्य स्मरणमात्रेण मृत्युर्भवेत् स्वयम्। इतीदं कथितं देवी ब्रह्मविद्याकलेवरं। त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं। सप्तकोटिमहामन्त्रास्
तत्रादौ कथिता प्रिये महागणपतेर्ये दिव्यं कवचन्मन्मुखोदितं गुरुर्भ्यस्य विधिर्वत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्याधिकारी जपादिषु देवमभ्यर्च्य विधिर्वत्ता पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जपत्वा दशांशं हवनादिकं ततस्तु सिद्धिकवचः पूर्णतामदनुपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूले नैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजाया फलमवाप्नुयात् विलिख्य भोजपत्रे तु स्वर्णस्तधारयेद्यदि कंठे वा दक्षिणे बाहु सकुर्यादासवज्जगत् त्रैलोक्यं सुभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति स्पर्धन् निर्धूर्य भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयंकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकम् श्रीगणपति अथर्वशीर्षं हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम्
बिन्दरुत्तररूपं नादः सन्धानं सहिता सन्धिः सैषा गणेशविद्या गणगर्षिः निसृगायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थो शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्थामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि
त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपते त्रैलोक्यमोहन कवचम् ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षणे पातु सर्वसिद्धिसमर्पकं। हृल्लेखासोत्रयो पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणं। ग्लौं गौं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वंशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानाय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयो स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वमग्रतः पातु गणेशः पृष्ठतस्तथा। दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः। दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपस्तथा। दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः। प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः। कौवेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः। अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः। एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः। इदं कवचमाहाम्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्युर्भवेत् स्वयम्। इतीदं कथितं देवी ब्रह्मविद्याकलेवरं। त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम्। सप्तकोटिमहामन्त्रास्तत्रादौ कथिता प्रिये। महागणपतेर्ये दिव्यं कवचन्मन्मुखोदितं। गुरुर्भ्यश्च विधिर्वत् कवचं यः पठेद्यतः। त्रिः सकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः। देशिकः सर्वमन्त्रेषु ह्याधिकारी जपादिषु। देवमभ्यर्च्य विधिर्वत्ता पुरश्चर्यां समाचरेत्। अष्टोत्तरशतं जपत्वा दशांशं हवनादिकं। ततस्तु सिद्धिकवचः पूर्णतामदनुपमः। मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते। वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे। पुष्पाञ्जल्यष्टकं दत्त्वा मूले नैव पठेत् सकृत्। अपि वर्षसहस्रायाः पूजाया फलमवाप्नुयात्। विलिख्य भोजपत्रे तु स्वर्णस्तधारयेद्यदि। कण्ठे वा दक्षिणे बाहु सकुर्यादासवज्जगत्। त्रैलोक्यं सुभवत्येव त्रैलोक्यविजयी भवेत्। तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च। मान्यानि कुसुमानीव सुखदानि भवन्ति हि। स्पर्धन् निर्धूर्य भवने लक्ष्मीर्वाणी मुखे वसेत्। इदं कवचमज्ञात्वा यो जपेत् गणनायकम्
न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयं सर्वविघ्ननिवारणं सर्वापत्तिकशमनं सर्वमोक्षस्य हेतुकम्। श्रीगणपति अथर्वशीर्षं हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं सहिता सन्धिः सैषा गणेशविद्या गणगर्षिः निसृगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति
सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधीयानु अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं विषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नान् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभीति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीमन्गणपते त्रैलोक्यमोहन कवचम्। ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षणी पातु सर्वसिद्धिसमर्पकं। हृल्लेखासोत्रयो पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणं। ग्लौं गौं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वंशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानाय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयो स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वमग्रतः पातु
गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपस्तथा दक्षिणस्यां गिरिजजो नैऋत्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्यामाखुवाहनः कौवेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहाम्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्युर्भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिता प्रिये महागणपतेर्ये दिव्यं कवचन्मन्मुखोदितं गुरुर्भ्यस्य विधिर्वत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथान्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्याधिकारी जपादिषु देवमभ्यर्च्य विधिर्वत्ता पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जपत्वा दशांशं हवनादिकं ततस्तु सिद्धिकवचः पूर्णतामदनुपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूले नैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजाया फलमवाप्नुयात् विलिख्य भोजपत्रे तु स्वर्णस्तधारयेद्यदि कंठे वा दक्षिणे बाहु सकुर्यादासवज्जगत् त्रैलोक्यं सुभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति स्पर्धन् निर्धूर्य भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयंकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकम्।